नमो नमः। मम नाम महक। नमो नमः। मम नाम काव्या। एतत् रामायणमस्ति। राजा दशरथः अयोध्याः नृपस्ति। श्रीरामस्य ज्येष्ठपुत्रमस्ति। माता आज्ञाय श्रीरामस्य 14 वर्षाणि वनम् अभवत्। श्रीराम सह माता सीताः श्रीलक्ष्मणम् अपि वनं गच्छतु। वने माता सीता हिरणं पश्यति। श्रीरामस्य हिरणपुष्टे गच्छतु। तदा माता सीता दृष्ट्वा रावणः तस्याः सौन्दर्यं अभवत्। अतः सः माता सीताम् अहतान्। तदा श्रीराम वानरसेनया सह माता सीतां पार्थ्य चिन्तित अभवत्। तदा हनुमान् आगत्य माता सीताय श्रीराम च रावणः युद्धं करोति। युद्धे श्रीराम विजय अभवत्। अस्तु।